नवं वर्षं नवं हर्षं नवा च सुखसम्पदा। अब्दोऽयं शोभनः यातु नवैषा कामना शुभा। अयि सुधे श्रोतारः, अस्य आङ्ग्लवर्षस्य अनया अन्तिमया संस्कृतसाप्ताहिकीति पत्रिकया सह उपस्थितोऽहं पुनीतत्रिपाठी। श्रोतारः, वर्षमिदं शुभाशुभवार्ताभिः सह सम्पन्नतां याति। अस्मदीया परम्परा मङ्गलाचरणत्रयस्य अस्ति, यतो हि वयम् आदौ मध्ये अन्ते च मङ्गलाचरणं कुर्मः। तदनुसारम् अस्याब्दस्य अन्तिममङ्गलकामनायुतं सुभाषितमादाय समुपस्थितास्ति अस्मदीया सहयोगिनी ऋचा झा। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसंपत्तिः पुण्याच्च तव दर्शनात्। अर्थात, हे प्रभु, आपके दर्शन से हमारे सभी पाप, दुख और दरिद्रता दूर हो जाते हैं और सुख संपत्ति पुण्य प्राप्त होते हैं। प्रियमित्राणि, अग्रे सरामः सम्प्रति प्रसङ्गप्रभागं प्रति, यत्र सुमधुरस्वरेण प्रसङ्गं गायति अस्मदीया सहयोगिनी रिङ्कू जोशी। प्रातः स्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमधोज्ज्वलफालदेशं। प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षुचापकुसुमेषु सृणीर्दधानां। प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयं पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम्। प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम्। प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति। यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्। अयि सम्मान्याः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थितास्ति अस्मदीया सहयोगिनी मुदिता वेतालः। प्रधानमन्त्री नरेन्द्र मोदी उत्तर प्रदेशस्य लखनऊ नगरे दिसम्बर् 25 राष्ट्रियप्रेरणास्थलस्य उद्घाटनम् अकरोत्। राष्ट्रियप्रेरणास्थले पूर्वप्रधानमन्त्रिणः अटल बिहारी वाजपेयिनः, दीनदयालोपाध्यायस्य, डॉक्टर श्यामाप्रसाद मुखर्जिनश्च प्रतिमाः सन्ति। बांग्लादेशे राजनीतिक ऊहापोहस्य मध्ये पूर्वप्रधानमन्त्रिणः खालिदा जियायाः पुत्रः तारिक रहमानः लण्डनतः प्रत्यागतः। असौ आगामी निर्वाचने बीएनपी दलस्य प्रधानमन्त्री प्रत्याशी भविष्यति। धन्यवादः। अयि संस्कृतसेवारताः प्रियाः श्रोतारः, साप्ताहिकी वार्तानन्तरं पुनः उपस्थितोऽस्मि। ज्ञानविज्ञानप्रभागान्तर्गतम् एकं साक्षात्कारमादाय अस्माभिः साकं संवादाय उपस्थितोऽस्ति अस्मदीया सहयोगिनया डॉक्टर साधना शर्मणा इत्यनया सह
विशिष्टातिथिः भारतीयपुरातत्त्वसर्वेक्षणे अतिरिक्तमहानिदेशकः डॉक्टर् आलोकत्रिपाठीवर्यः। मन्येऽहं यत् अनेन संवादेन भवन्तः सर्वे निश्चयमेव लाभान्विताः भविष्यन्ति। तर्हि आगच्छन्तु शृण्मः साक्षात्कारोऽयम्। नमो नमः। आकाशवाण्यां संस्कृतसाप्ताहिक्याः ज्ञानविज्ञान अंशे अहं डॉक्टर साधना शर्मा भवतां सर्वेषां हार्दिकं स्वागतं करोमि। अद्य अस्माभिः सह संवादाय सन्ति भारतीयपुरातत्त्वसर्वेक्षणस्य अपरमहानिदेशकाः, प्रख्याताः इतिहासाचार्याः, समुद्रस्य विषये तथा जलनिमग्नपुरातत्त्वस्य च विषये अग्रगण्याः विशेषज्ञाः डॉक्टर आलोक त्रिपाठी महोदयाः। भवन्तः वाराणस्याः ज्ञानवापी परिसरे सर्वेक्षणदलस्य नेतृत्वं कुर्वन्ति। तथैव अंडर वाटर आर्कियोलॉजिकल विंग इत्यस्य अध्यक्षरूपेण अनुसन्धानं नवदिशां दत्तवन्तः। प्रिंस रॉयल जलयानस्य अवशेषाणाम् अन्वेषणं भवतां महत्वपूर्णाः उपलब्धयः सन्ति। महोदय, स्वागतं श्रीमताम्। नमस्कारः। आकाशवाण्याः संस्कृत साप्ताहिकी कार्यक्रमे संलग्नेभ्यः सदस्येभ्यः श्रोतृभ्यः च सादरम् अभिवादये। अहं संस्कृतं पठामि, शृणोमि, लिखामि च। एतेषु क्षेत्रेषु मम सततम् अभ्यासः अस्ति, किन्तु अहं वक्तुं पारङ्गता न। अतः यदि मम भाषणे किञ्चित् स्खलं भवति तर्हि अहं पूर्वमेव क्षमा प्रार्थये। महोदय, यद्यपि भवद्भिः अभिवादने एव संस्कृतभाषायाम् आत्मीयनिष्ठा दर्शिता, किन्तु तथापि जिज्ञासा वर्तते यत् संस्कृतभाषायां भवतः निष्ठा कीदृशी? एतत् कथनं कथमपि अनुचितं नास्ति यत् अस्माकं प्राचीनतमः लिखितः इतिहासः संस्कृतभाषायामेव सुरक्षितः अस्ति। संस्कृतग्रन्थेषु ऐतिहासिकतथ्यानां विशालं बहुविधं भाण्डारम् उपलब्धं वर्तते। यदि प्राचीनभारतस्य इतिहाससम्बद्धाः सूचना सम्यक् रूपेण एकत्र कर्तुम् इच्छामः तर्हि संस्कृतग्रन्थानाम् अध्ययनम् अत्यन्तम् अनिवार्यम् अस्ति। संस्कृतसाहित्ये इतिहासेन सह एव अस्माकं प्राचीनं ज्ञान विज्ञानं, कला, शिल्पं, तन्त्रज्ञानं, पर्यावरणचिन्तनं, चिकित्साविज्ञानं, भूगोलशास्त्रं च एतेषां सर्वेषां मूलसूचनाः निहिताः सन्ति। एतानि सर्वाणि अस्माकम् अतीतं समग्ररूपेण ज्ञातुं महत्वपूर्णानि साधनानि भवन्ति। अतः इतिहास संस्कृतभाषा च पृथक् न। इतिहासः संस्कृत विना अपूर्णः एव भवति। अहं तु संस्कृतसाहित्यम् इतिहासस्य एकं महत्वपूर्णं स्रोतरूपेण एव पश्यामि। महोदय, भवद्भिः प्रतिपादितं यत् संस्कृतसाहित्यम् इतिहासस्य प्रमुखं प्रामाणिकं च स्रोतः वर्तते। यदा इतिहासः शिलासु उत्कीर्णः भवति तदा प्रामाणिकता ज्ञातव्या भवति। तर्हि अस्मिन्नेव सन्दर्भे भारतीयपुरातात्विकधरोहरस्य संरक्षणे संस्कृत अभिलेखानां का भूमिका? शिलासु तथा अन्येषु पदार्थेषु उत्कीर्णाः अभिलेखाः इतिहासस्य अत्यन्तं प्रामाणिकाः प्रलेखाः सन्ति। एते अभिलेखाः विविधासु प्राचीनासु भाषासु लभ्यन्ते। यहि इतिहाससम्बद्धाः अत्यन्तं स्पष्टाः च सूचनाः प्राप्यन्ते। अनेके महत्वपूर्णाः प्राचीनाः अभिलेखाः संस्कृतभाषायामेव उत्कीर्णाः सन्ति। तेषां पठनेन एतादृश्यः सूचनाः लभ्यन्ते याः अन्यैः केश्चित् अपि श्रोतभिः न उपलब्धाः भवन्ति। संस्कृत अभिलेखाः भारतीय इतिहासस्य प्रामाणिकतां स्थापयितुम् अत्यन्त उपयोगिनः सिद्धाः सन्ति। अतः भारतीयपुरातात्विकधरोहरस्य संरक्षणे संस्कृतभाषायाः तथा संस्कृत अभिलेखानां भूमिका अतीव महत्वपूर्णा अस्ति। महोदय, भवद्भिः प्रतिपादितं यत् संस्कृतसाहित्यम् इतिहासस्य प्रमुखं प्रामाणिकं च स्रोतः वर्तते। यदा इतिहासः शिलासु उत्कीर्णः भवति तदा प्रामाणिकता ज्ञातव्या भवति। तर्हि अस्मिन्नेव सन्दर्भे भारतीयपुरातात्विकधरोहरस्य संरक्षणे संस्कृत अभिलेखानां का भूमिका? प्राचीनकाले घटितानां बहूनां महत्वपूर्णानां विषयाणां सूचनाः संस्कृतग्रन्थेभ्यः एव प्राप्यन्ते। पुरातात्विक उत्खननेन प्राप्ताः अवशेषाः प्रायः अत्यन्तं सीमिताः तथा विनष्टावस्थायाम् एव भवन्ति। यैः
सहस्रवर्षेभ्यः पूर्वं घटितानां घटनानां व्यक्तीनां स्थानानां च प्रामाणिकरूपेण परिचयः अत्यन्तकठिनं भवति। परन्तु संस्कृतसाहित्ये उपलब्धाभिः सूचनाभिः एतेषाम् अवशेषाणां विश्लेषणस्य यदा समन्वयः क्रियते तदा तेषां परिचयः तथा उपयोगिता स्पष्टा जायते। उदाहरणस्वरूपेण प्राचीनसाहित्ये अनेकेषां स्थानानां नामानि विवरणानि च लभ्यन्ते। एतेषां स्थलेषु उत्खननेन प्राप्तानाम् अवशेषाणां यदि साहित्ये वर्णिताभिः सूचनाभिः सह मेलनं क्रियते तर्हि तेषां स्थानानां स्वरूपं परिचयः उपयोगः च अधिकतया सम्यक् रूपेण अवगन्तुं शक्यते। अतः निस्सन्देहं वक्तुं शक्यते यत् संस्कृतग्रन्थाः पुरातात्विक अध्ययनेषु निर्णायकं भूमिकां निर्वहन्ति। एतत् तु सत्यमेव यत् संस्कृतस्य आलोकः यदा प्राप्यते तदा इतिहासः सजीवः जायते। अस्मिन्नेव सन्दर्भे जिज्ञासा वर्तते यत् पुरातात्विक अनुसन्धाने संस्कृतग्रन्थाणां मार्गदर्शनं भवतः अनुभवे कथम् उपयुक्तम्? अस्मिन् अवसरे अहम् आकाशवाणी माध्यमेन केवलम् एतदेव वक्तुम् इच्छामि यत् भारतस्य इतिहासः प्राचीनः समृद्धः च अस्ति, यस्मिन् इतिहासे अद्यापि अनेके पक्षाः अनेकानि क्षेत्राणि अवगन्तुं शेषाणि सन्ति। पाश्चात्यसंस्कृतेः प्रभावेण वयं स्वभाषां विस्मृत्य स्वमूलेभ्यः दूरं गतवन्तः। भाषाज्ञानस्य अभावे प्राचीनग्रन्थेषु निहितं ज्ञानभाण्डारं वयं सम्यक् रूपेण अवगन्तुं न शक्नुमः। कस्तूरीमृगसदृशां वयं स्वकीय एव भाषासु निहितं ज्ञानभण्डारम् अपरिज्ञाय वैदेशिकभाषाणां वैदेशिकज्ञानानां तृष्णयां धावामः। इदानीं समयः आगतः अस्ति यत् वयं स्वदेशे स्वभाषासु एव निहितानां ज्ञानविज्ञानयोः सुगन्धानां स्रोतांसि जानीयाम्। तानि च प्राप्तुं प्रयतामहे। संस्कृतभाषाज्ञानं न केवलम् अस्मान् स्वसंस्कृत्या परम्पराभिः च संयोजयति, अपितु ज्ञानविज्ञानस्य या सम्पदा अस्ति तया सह अपि अस्मान् संयोजयति। समग्रस्य विश्वस्य कल्याणं कर्तुं समर्था अस्ति एषा भाषा। महोदय, भवता साकं संवादेन अस्माकं श्रोतारः संस्कृतभाषायाः ऐतिहासिकं वैज्ञानिकं च महत्त्वं ज्ञातवन्तः। भारतीय पुरातात्विक धरोहरस्य संरक्षणे संस्कृतस्य अनिवार्यता अपि स्पष्टा जाता। इतिहासस्य आचार्यरूपेण भारतीय पुरातत्व सर्वेक्षणस्य अपर महानिदेशकस्य च रूपेण भवतः अनुभवः अस्माकं कृते अत्यन्तं प्रेरणाप्रदः अस्ति। आकाशवाण्याः पक्षतः भवतः हार्दिकीं कृतज्ञतां ज्ञापयामः। पुनः कस्मिंश्चित् अपि संस्करणे भवद्भिः साकं संवादः स्यात् इति कामयामहे। अहम् आकाशवाण्याः कृते तथा डॉक्टर साधना शर्मा महोदये भवत्याः कृते सहृदयं कृतज्ञतां ज्ञापयामि। यै मम विचारान् प्रकटयितुम् अवसरं प्राप्तः। तथैव असम विश्वविद्यालये संस्कृत विभागस्य सह आचार्यस्य डॉक्टर गोविंद शर्मणः कृते धन्यवादान् अर्पयामि, येन संस्कृत साप्ताहिकी कार्यक्रमे मम विचाराणां संस्कृत भाषायाम् अभिव्यक्तौ अनुवाद सहायता कृता। नमः सर्वेभ्यः। अयि रसिकाः श्रोतारः, आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे, यत्र विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीय सहयोगी गणेश हेगड़े। केन्द्रीय संस्कृत विश्वविद्यालये विभिन्नेषु स्नातकोत्तर व्यावसायिक पाठ्यक्रमेषु प्रवेशार्थं CUET PG 2026 इत्यस्य माध्यमेन आवेदनानि आमन्त्रितानि सन्ति। प्रवेशपरीक्षा NTA इति राष्ट्रिय परीक्षण अभिकरणद्वारा आयोजयिष्यते। आवेदनानि पूरयितुम् अन्तिमा तिथिः जनवरी मासस्य 14 दिनाङ्कः वर्तते। भारतसर्वकारस्य शिक्षामन्त्रालयेन अथ राष्ट्रिय पुस्तकन्यासेन च विगत मार्च मासे आरब्धायां प्रधानमन्त्री युवा लेखक मार्गदर्शन योजनायां
संस्कृतविषये सम्पूर्णे देशे एकमात्रचयनरूपेण केन्द्रीयसंस्कृतविश्वविद्यालयस्य जयपुरपरिसरस्य छात्रः नरेन्द्रप्रतापसिंहः चयनितः। नरेन्द्रप्रतापसिंहस्य विशिष्टोपलब्धये कुलपतिः प्रोफेसर् श्रीनिवासवरखेडिवर्यः अथ जयपुरपरिसरस्य निदेशकः प्रोफेसर् रमाकान्तपाण्डेयः सगर्वं हर्षं प्रकटितवन्तौ। वेरावलस्थे श्री सोमनाथ संस्कृतविश्वविद्यालये ऐषमः शोधकार्यशालायाः समापनसत्रं कुलपतेः प्रोफेसर् सुकान्तकुमारसेनापतिवर्यस्य आध्यक्षे सुसम्पन्नम्। अयि संस्कृतसमाराधकाः अधुना कार्यक्रमस्य अग्रे बालवल्लरीप्रभागे बालानां सुखबोधाय आत्मानुरञ्जनाय च सुषमा कुमारी प्रस्तौति एकां रुचिकरां कथाम्। बालाः अद्यस्तनीये बालमनोवल्लरी संस्करणे अहं साधु स्वभावः इत्यस्मिन् विषयम् आधृत्य एकां कथां श्रावयिष्यामि। एकस्मिन् उपवने स्थिताः आम्रवृक्षाः परस्परं वार्तालापं कुर्वन्तः आसन् यत् मनुष्याः तेषां पक्वानि फलानि त्रोटयित्वा नयन्ति, परन्तु कृतज्ञतायाः एकम् अपि शब्दं तान् प्रति नैव कथयन्ति। अहो तेषाम् इमां कृतघ्नतां धिक् धिक्। वृक्षाणां समीपतः निस्सरन् कश्चित् पथिकः तेषाम् इमां वार्तां श्रुतवान्। किञ्चित् तत्र स्थित्वा च तान् अब्रवीत्, अस्मिन् भवद्भ्यः कृतज्ञतायाः प्रकाशनस्य का वार्ता? भवतां स्वभावः फलोत्पादनम्, तद्भवद्भिः क्रियते, करिष्यते अपि च एव। इयं भवदीया विवशता, पुनः विवशतायाः लाभं कः न गृह्णाति इति कथयित्वा सः अग्रे प्रस्थितः इति। साधुः स्वप्रकृतेस्त्यागं कुरुते न कदाचन, एतद् वैवश्यस्तस्य लाभं गृह्णाति को नहीं। अर्थात सज्जन अपनी प्रकृति का त्याग नहीं करता है और उसका विवशता से लाभ कौन नहीं लेता है। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतमिति। यस्मिन् प्रभागे नानाविध वाक्यानि ऐक्यभावयुतासु भाषासु प्रस्तूयते कृष्णप्रसादोपाध्यायेन। प्रथमं वाक्यं। डिसेम्बर मासस्य 25तमः दिनाङ्कः भारतस्य प्राक्तनप्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य जन्मदिवसोऽपि वर्तते। दिसंबर महीने की 25वीं तारीख भारत के पूर्व प्रधानमंत्री अटल बिहारी वाजपेयी जी का जन्मदिन भी है। दिसंबर महीना को 25 तारीख भारत का पूर्व प्रधानमंत्री अटल बिहारी वाजपेयी जी को जन्मदिन पनि हो। श्रीमान अटल बिहारी वाजपेयी वर्यः उत्कृष्टतमस्य राजनेत्रा सह उन्नत श्रेण्याः कविरपि आसीत्। श्री अटल बिहारी वाजपेयी जी उत्कृष्ट स्तर के राजनेता के साथ साथ उन्नत श्रेणी के कवि भी थे। श्रीमान अटल बिहारी वाजपेयी जी उत्कृष्ट श्रेणी का राजनेता होने का साथ साथ उन्नत श्रेणी का कवि पनि हुनुहुन्थ्यो। तृतीयं वाक्यं। श्रीमतः अटल बिहारी वाजपेयी वर्यस्य प्रधानमन्त्रित्वकाले समारब्धा राष्ट्रीय राजमार्गाणां संयोजनस्य प्रधानमंत्री चतुर्भुज योजना एका उन्नततमा योजना आसीत्। श्रीमान अटल बिहारी वाजपेयी जी के प्रधानमंत्रित्व काल में शुरू हुई राष्ट्रीय राजमार्गों के जोड़ने की प्रधानमंत्री चतुर्भुज योजना एक उन्नत श्रेणी की योजना थी। नेपाली भाषायां श्रीमान अटल बिहारी वाजपेयी जी को प्रधानमंत्रित्व काल में शुरू भएको राष्ट्रीय राजमार्गहरूको जोड्ने कार्यक्रम प्रधानमंत्री चतुर्भुज योजना एउटा उन्नत श्रेणीको योजना थियो। अद्य वयं सश्रद्धं वाजपेयी वर्यं स्मरामः। धन्यवादः। प्रियाः श्रोतारः, आगतागमनवेला अधुना, किन्तु आगामि सप्ताहे पुनर्मेलिष्यामः इति अस्ति मे वचनम्। तावत्पर्यन्तं भवन्तः सर्वे स्वीयजिज्ञासां प्रतिपुष्टिप्रक्रियाम् अस्मभ्यं प्रेषयितुं शक्नुवन्ति। अस्माकम् ईमेल सङ्केतो वर्तते nstsanskrit@gmail.com इति। नमो नमः। नववर्षस्य हार्दाः शुभकामनाः।